Namaste devotees. Kanakadhara Stotra is a very powerful mantra. This mantra is related to Mother Goddess Mahalakshmi. By listening to this powerful mantra, financial problems will be solved, happiness will be obtained, problems related to health will also be solved, and good name and fame will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः। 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 यत्कटाक्षसमुपासनाविधिः। सेवकस्य सकलार्थसम्पदः। यत्कटाक्षसमुपासनाविधिः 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 सेवकस्य सकलार्थसम्पदः।